वृगभृगुमुनिमोहिन्यम्बरीषादिवृत्तेष्वयि तव हि महत्त्वं सर्वशर्वादिजैत्रम् स्थितमिह परमात्मन्निष्कळार्वागभिन्नं किमपि यदवभादं तद्विरूपं तवैव वृगभृगुमुनिमोहिनी अम्बरीष आदिवृत्तेषु अयि तव हि महत्त्वं सर्व आदिजैत्रम् वृगभृगुमुनिमोहिन्यम्बरीषादिवृत्तेष्वयि तव हि महत्त्वं सर्वशर्वादिजैत्रम् स्थितम् इह परमात्मन् निष्कळ निष्कळार्वागभिन्नं किमपि यदवभादं तद्धि रूपं तवैव स्थितमिह परमात्मन्निष्कळार्वागभिन्नं किमपि यदवभादं तद्विरूपं तवैव मूर्तित्रयेश्वर सदाशिवपञ्चकं यत् प्राहुः परात्मवपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविगुण्डपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे मूर्तित्रय ईश्वर सदाशिवपञ्चकं यद् प्राहुः परात्मवपुः एव सदाशिवः अस्मिन् मूर्तित्रयेश्वर सदाशिवपञ्चकं यत् प्राहुः परात्मवपुरेव सदाशिवोऽस्मिन् तत्र ईश्वरः तु सः विगुण्डपदः त्वम् एव त्रित्वं पुनः भजसि सत्यपदे त्रिभागे तत्रेश्वरस्तु सविगुण्डपदस्त्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे तत्रापि सात्विकतनुं तव विष्णुमाहोर्दाता तु सत्त्वविरलो रजसैव पूर्णा सत्त्वोत्कटत्वमपि चास्ति तमो विकार चेष्टादिकं च तव शङ्करनाम्नि मूर्तौ तत्र अपि सात्विकतनुं तव विष्णुम् आहुः दाता तु सत्त्वविरलः रजसा एव पूर्णः तत्रापि सात्विकतनुं तव विष्णुमाहोर्दाता तु सत्त्वविरलो रजसैव पूर्णा सत्त्व उत्कटत्वम् अपि च अस्ति तमोविकार चेष्टादिकं च तव शङ्करनाम्नि मूर्तौ सत्त्वोत्कटत्वमपि चास्ति तमोविकार चेष्टादिकं च तव शङ्करनाम्नि मूर्तौ तं च त्रिमूर्त्यधिगतं परपूरुषं त्वां सर्वात्मनाभिगलु सर्वमयत्वहेदो शंसन्ध्युपासनविधौ तदभिस्वदस्तु
त्वद्रूपमित्यधिदृढं बहुन प्रमाणम् तं च त्रिमूर्ति अधिगतं परपूरुषं त्वां तं च त्रिमूर्त्यधिगतं परपूरुषं त्वां सर्वात्मना अपि गलु सर्वयत्वहेदोः सर्वात्मनापि गलु सर्वमयत्वहेदो शंसन्ति उपासनविदौ तद् अपि स्वतः तु शंसन्त्युपासनविदौ तदपि स्वतस्तु त्वद् रूपम् इति अधिदृढं बहु न प्रमाणम् त्वद्रूपमित्यधिदृढं बहु न प्रमाणम् श्रीशङ्करोऽपि भगवान् सकलेषु तावत् त्वामेव मानयति यो न हि पक्षपाती त्वन्निष्टमेव स हि नाम सहस्रकारि व्याख्यद्भवस्तुतिपरश्च गतिं गदोन्दे श्रीशङ्करः अपि भगवान् सकलेषु तावद् त्वाम् एव मानयति यः न हि पक्षपाती श्रीशङ्करोऽपि भगवान् सकलेषु तावत् त्वामेव मानयति यो न हि पक्षपाती त्वन्निष्टं त्वन्निष्ठम् एव त्वन्निष्टमेव स हि नाम सहस्रगादि व्याख्यद् भवल् स्तुतिपरः च गदः अन्ते त्वन्निष्टमेव स हि नाम सहस्रगादि व्याख्यद् भवल् स्तुतिपरश्च गतिं गदोन्दे मूर्तित्रयादिकमुवाच मन्त्रशास्त्रस्यादौ कलाय सुषमं सकलेश्वरं त्वाम् ध्यानं च निष्कळमसौ प्रणवे गलुक्त्वा त्वामेव तत्र सकलं निजगादनान्यम् मूर्तित्रय अधिकम् उवाच च मूर्तित्रयादिकमुवाच च मन्त्रशास्त्रस्यादौ कलाय सुषमं सकल ईश्वरं त्वाम् मूर्तित्रयादिकमुवाच च मन्त्रशास्त्रस्यादौ कलाय सुषमं सकलेश्वरं त्वाम् ध्यानं च निष्कळम् असौ प्रणवे गलुक्त्वा त्वामेव तत्र सकलं निजगाद न अन्यम् ध्यानं च निष्कळमसौ प्रणवे गलुक्त्वा त्वामेव तत्र सकलं निजगाद नान्यम्
समस्तसारेज पुराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक्सत्यपदत्रिभागदा परं पदं ते कथितं न शूलिना समस्तसारेज पुराणसङ्ग्रहे विसंशयं त्वद् महिमा एव वर्ण्यते समस्तसारेज पुराणसङ्ग्रहे विसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक्सत्यपद त्रिभागदः परं पदं ते कथितं न शूलिनः त्रिमूर्तियुक्सत्यपदत्रिभागदा परं पदं ते कथितं न शूलिना यद्ब्राह्मकल्प इह भागवदद्वितीयस्कन्धोदितं वपुरनावृतमीशदात्रे तस्यैव नाम हरिशर्वमुखं जगादा श्रीमाधवः शिवपरोऽपि पुराणसारे यद् ब्राह्मकल्पे इह भागवत द्वितीय स्कन्ध उदितं भागवत द्वितीयस्कन्धोदितं वपुः अनावृतम् ईश अनावृतमीश दात्रे वपुरनावृतमीश दात्रे यद्ब्राह्मकल्प इह भागवत द्वितीय स्कन्धोदितं वपुरनावृतमीश दात्रे तस्यैव नाम हरिशर्वमुखं जगाद श्रीमाधवः शिवपरः अपि पुराणसारे तस्यैव नाम हरिशर्वमुखं जगाद श्रीमाधवः शिवपरोऽपि पुराणसारे ये स्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या व्यासो हि तेन कृतवानधिकारिहेदो स्कान्दादिकेषु तव हानिभजोऽर्थवादै ये स्वप्रकृति अनुगुणाः गिरिशं भजन्ते स्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या ये स्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या व्यासः हि तेन कृतवान् अधिकारिहेतोः स्कान्दादिकेषु तव हानिवजः अर्थवादैः हानिवजोऽर्थवादै व्यासो हि तेन कृतवान् अधिकारिहेतो स्कान्दादिकेषु तव हानिवजोऽर्थवादै भूतार्थकीर्तिरनुवादविरुद्धवादौ त्रेधार्थवादगदय गलुरोजनार्था स्कान्दादिकेषु बहवोऽत्र विरुद्धवादास्तुत्तामसत्त्वपरिभूत्युपशिक्षणाद्या भूत अर्थकीर्तिः अनुवाद विरुद्धवादौ त्रेधा अर्थवादगदयः गलु रोचनार्थाः
भूतार्थकीर्तिरनुवादविरुद्धवादौ त्रेधार्थवादगदय गलुरोजनार्था स्कान्दादिकेषु बहवः अत्र विरुद्धवादाः त्वद् तामसत्व परिभूति उपशिक्षणाद्याः स्कान्दादिकेषु बहवोऽत्र विरुद्धवादास्त्वत्तामसत्व परिभूत्युपशिक्षणाद्या यत्किञ्चिदप्यविदुषाभिविभो मयोक्तं तन्मन्त्रशास्त्रवचनाद्यभिदृष्टमेव व्यासोक्तिसारमय भागवतो भगीता क्लेशान् विदूय कुरु भक्तिभरं परात्मन् यद् किञ्चिद् अपि अविदुषा अपि विभो मया उक्तं मयोक्तं यत् किञ्चिदप्यविदुषापि विभो मयोक्तं तद् मन्त्रशास्त्रवचनादि अभिदृष्टम् एव तन्मन्त्रशास्त्रवचनाद्यभिदृष्टमेव व्यास उक्तिसारमय भागवत उपगीता व्यासोक्तिसारमय भागवतोपगीता क्लेशान् विदूय कुरु भक्तिभरं परात्मन् क्लेशान् विदूय कुरु भक्तिभरं परात्मन्